अभिवादे अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीटी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी रोजगार मेलकावधौ अद्य दृश्यश्रव्यमाध्यमेन 51,000-सहस्राधिकेभ्यः नवनियुक्तेभ्यः युवभ्यः प्रदद्यात् नियुक्तिपत्राणि। आयुर्वेद दिवसावसरे प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां स्वास्थ्यक्षेत्रसम्बद्धाः अनेकाः परियोजनाः उद्घाटयेत्, अनेकासां च शिलान्यासं कुर्यात् असौ। महाराष्ट्रराज्ये नामाङ्कनार्थम् अद्य अन्तिमं दिनं। भाजपादलेन स्वसहयोगिदलेभ्यः 4 आसनेषु प्रत्याशिघोषणायै अवसरः कल्पितः। झारखण्ड विधानसभा निर्वाचनस्य द्वितीयचरणाय अद्य नामाङ्कनार्थमपि अन्तिमं दिनं। नवम्बर् मासिके 20 दिनाङ्के भविष्यति द्वितीयचरणपरं मतदानम्। धनत्रयोदश्या सह अद्य प्रभृति एव दीपावली महापर्वणः शुभारम्भः। आपणानि सन्ति प्रदीप्तानि, लोकाः प्रभूतमात्रायां क्रयणं कुर्वन्तः सन्ति। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य 51,000-सहस्राधिकेभ्यः नवनियुक्तेभ्यः युवजनेभ्यः नियुक्तिपत्राणि प्रदद्यात्। एतेन सहैव प्रधानमन्त्री अद्य धन्वन्तरि जयन्त्यवसरे किं च नवमे आयुर्वेद दिवसावसरे स्वास्थ्यक्षेत्रसम्बद्धानाम् अनेकासां परियोजनानां शुभारम्भम्, उद्घाटनं, शिलान्यासं च कुर्यात्। ऋषिकेश स्थितम् अखिल भारतीय आयुर्विज्ञान संस्थानं देशस्य प्रथमां हेली एम्बुलेन्स् इति आकाशीय रोगी वाहन सेवां समारभेत। प्रधानमन्त्री नरेन्द्र मोदी अथ केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्री JP नड्डा दृश्य श्रव्य माध्यमेन हेली एम्बुलेन्स् इत्येतां सेवाम् उद्घाटयेताम्। उद्घाटनकाले उत्तराखण्ड राज्यीयः मुख्यमन्त्री पुष्कर सिंह धामी अपि उपस्थितः भवेत्। हेली एम्बुलेन्स् इत्येतया सेवया रोगिणां प्राणरक्षणम् अतिमात्रं भविष्यति। हेली एम्बुलेन्स् इत्येतस्यां सेवायां वेण्टिलेटर् इति आपत्प्राणसञ्चारयन्त्रेण सह अन्यानि सर्वाणि जीवनरक्षकोपकरणानि उपलब्धानि भवेयुः। तत्र चिकित्सकेन सह अपेक्षिताः सेवाकर्मिणः अपि भवेयुः। ऋषिकेश में भारत की पहली हेली एम्बुलेंस शुरू होने जा रही है, जिसका उद्घाटन स्वयं प्रधानमंत्री मोदी जी वर्चुअल माध्यम से करेंगे। और ये जो कार्यक्रम है, ये इसमें हमारी जो एम्बुलेंस है उसके लिए 100 नॉटिकल माइल्स का जो लिमिट है वो तय है, जो कि उत्तराखंड के जो भी मरीज़ जो अगर तो डिज़ास्टर का शिकार हो जाते हैं या उनको कोई इमरजेंसी प्रॉब्लम हो जाती है, उसके लिए इवैक्यूएशन के लिए इस हेली एम्बुलेंस को यूज़ किया जाएगा। महाराष्ट्र विधानसभा निर्वाचनम् आलक्ष्य राजनीतिकदलानि स्वसज्जतायां संलग्नानि सन्ति। एतन्मध्ये महाराष्ट्र नवनिर्माण सेना इति दलेन आगामि विधानसभा निर्वाचनाय 10 प्रत्याशि समन्विता स्वीया 7मी सूचिः प्रकाशिता अस्ति। महाराष्ट्र नवनिर्माण सेना इति दलेन सर्वेषु आसनेषु निर्वाचनरणे सहभागितां कर्तुं निर्णीतमस्ति इति अवधेयम्। प्रधानमन्त्री नरेन्द्र मोदी अथ भारतं समागतस्य स्पेन् देशस्य प्रधानमन्त्री पेड्रो साञ्चेस् इत्येषः प्रतिनिधिमण्डलस्तरीयां वार्तां कृतवन्तौ। अत्रान्तरे द्वयोः देशयोः मध्ये प्रमुखेषु क्षेत्रेषु सहयोगपरा सहमतिः समाचरिता। युगपदेव बेङ्गलूरुनगरे स्पेनिश् वाणिज्यदूतावासस्य स्थापनायाः तावत् बार्सिलोना इति स्थले भारतीयवाणिज्यदूतावासस्य सञ्चालनार्थमपि घोषणा सञ्जाता।
अत्रान्तरे भारत स्पेन मध्ये पारस्परिक निवेशस्य सुविधायै द्रुतगामी तन्त्रस्य स्थापना अपि भविष्यति इति निर्णयः नेतृद्वयेन अपि प्रशंसितः। प्रधानमन्त्रिणः मोदिनः अथ स्पेन देशस्य प्रधानमन्त्रिणः मध्ये समाचरिते प्रतिनिधिमण्डलस्तरीये वार्तावधौ शिक्षाक्षेत्रजगता सम्बद्धं निर्णयानुसारं वलाडोलिड इति विश्वविद्यालये हिंदी साहित्यं समेत्य भारतीयाध्ययनार्थं ICCR इत्येतस्य भारतीय सांस्कृतिक संबंध परिषदः स्थापना भविष्यति। नूतना भारतीया शिक्षानीतिः शिक्षाक्षेत्रे अभिनवं परिवर्तनं समाचरति इति एतस्मिन् सन्दर्भे प्रधानमन्त्री मोदी प्रमुखानां स्पेनिश विश्वविद्यालयानां भारतीय संस्थानैः समं शैक्षणिकानुसन्धान सहयोगदिशि संयोजयितुं प्रोत्साहितवान्। अत्रान्तरे प्रधानमन्त्री नरेन्द्र मोदी कथितवान् यत् स्पेन देशेन समं भारतस्य सम्बन्धाः अनेकेषु क्षेत्रेषु अपि महत्त्वपूर्णाः सन्ति। सः इतोपि उक्तवान् यत् वैश्विकशान्तिं स्थापयितुं देशद्वयमपि महत्त्वपूर्णां भूमिकां निभालयिष्यति। C295 प्लांट के उद्घाटन के साथ साझेदारी के एक नए अध्याय की शुरुआत भी हुई है। एक्सेलेंसी, हमारी साझेदारी सदियों पुरानी है। लोकतंत्र और रूल ऑफ लॉ जैसी वैल्यूज में साझा विश्वास हम दोनों को जोड़ता है। इकोनॉमी, डिफेंस, फार्मा, IT, साइंस एंड टेक्नोलॉजी, रिन्यूएबल एनर्जी जैसे कई क्षेत्रों में हमारा मजबूत सहयोग है और हम दोनों वैश्विक शांति, समृद्धि और सहयोग पर बल देते हैं। एक्सेलेंसी, पीपल टू पीपल कांटेक्ट हमारे संबंधों का मजबूत नींव प्रदान करता है। तावत् स्पेन देशस्य प्रधानमन्त्री पेड्रो सांचेज इत्येषः कथितवान् यत् तदीया एषा भारतयात्रा द्विपक्षीयसम्बन्धान् अतोपि सुदृढां करिष्यति। अथ निवेश, रेल, सांस्कृतिकादानप्रदानसम्बद्धेषु क्षेत्रेषु उभौ अपि देशौ अधिकं सहयोगं करिष्यतः। I am certain that this visit will strengthen our bilateral relations and will honor the weight and influence that both India and Spain have in the world. A voice and influence that multiplies when our countries work together. I'm also pleased that today we are endorsing an ambitious joint declaration framing the various areas of our collaboration. We celebrate the signing of several agreements in the fields of investment, railways, customs, cultural exchanges, and we look forward to expanding the list soon to reflect the richness and depth of our ties. अत्रान्तरे नेतृद्वयं व्यापारिक प्रतिनिधिमण्डलेन समं मेलनमपि आचरितवत्। तत्रैव गुजरात राज्यस्य वडोदरा स्थले प्रधानमन्त्री मोदी विमानपत्तनस्थलात् टाटा सेंटर इति केन्द्रं यावत् एकां मार्गयात्रां समाचरितवान्, यत्र जनाः स्पेन देशस्य प्रधानमन्त्रिणः भव्यं स्वागतं समाचरितवन्तः। भारतीयकलायाः भव्यरिक्थं नयनगोचरीभूतम् अत्रान्तरे। सममेव टाटा एयरक्राफ्ट कॉम्प्लेक्स इत्येतस्य परिसरस्य प्रधानमन्त्रीद्वयेन संयुक्तरूपेण उद्घाटनमपि समाचरितम्। केन्द्रमिदं भारतीयसेनायै विमानानां निर्माणं करिष्यति। अवधेयं यत् द्विवर्षपूर्वं प्रधानमन्त्री नरेन्द्र मोदी टाटा एयरक्राफ्ट कॉम्प्लेक्स इत्येतस्य निर्माणपराम् आधारशिलां स्थापितवान् आसीत्। महाराष्ट्र विधानसभा निर्वाचने नामाङ्कनं कर्तुम् अद्य अन्तिमं दिनमस्ति। नामाङ्कनपत्राणां निरीक्षणं श्वः भविष्यति। नवम्बर् मासस्य 4 दिनाङ्कं यावत् प्रत्याशिनः नाम प्रति स्वीकर्तुं शक्ष्यन्ति। राज्यस्य सर्वेषु अपि 88,200 आसनेषु नवम्बर् मासस्य 20 दिनाङ्के एकस्मिन्नेव चरणे मतदानं भविष्यति। मतगणना च नवम्बर् मासस्य 23 दिनाङ्के भविष्यति।
झारखण्ड विधानसभा निर्वाचनस्य द्वितीयचरणे नामाङ्कनार्थम् अद्य अन्तिमं दिनमस्ति। नवम्बर् मासिके 20 दिनाङ्के द्वितीयचरणपरं मतदानं तत्र भविष्यति। द्वितीयचरणे तावत् 8 विधानसभाक्षेत्रेषु मतदानं भविष्यति। एतदर्थं 32,600 प्रत्याशिनः नामाङ्कनं प्रपूरितवन्तः। उत्तरप्रदेशस्य वाराणसी नगरे स्थितस्य भारतीय प्रौद्योगिकी संस्थानस्य BHU इत्येतस्य 13 दीक्षान्तसमारोहः गतदिने आयोजितः। कार्यक्रमे केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः मुख्यातिथित्वेन सम्मिलितः अभवत्। अत्रान्तरे संस्थानस्य प्रायः 6,90,000 छात्रछात्राः उपाधिं प्राप्तवन्तः। देशः प्रतिवर्षं सरदार वल्लभभाई पटेल वर्यस्य जयन्त्याः अवसरे अक्टोबर् मासस्य 31 दिनाङ्के राष्ट्रिय ऐक्यदिवसम् आचरति। राष्ट्रियैक्यदिवसात् पूर्वम् अद्य केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः प्रातः मेजर ध्यानचंद स्टेडियम इत्यत्र एकता दौड़ इति उपक्रमाय हरितध्वजं प्रदर्शयेत्। एषः धावनक्रमः देशस्य विविधतायाम् ऐक्यभावजागरणाय अथ राष्ट्रियाखण्डता संवर्धनाय आयोज्यते। पर्वकालः साम्प्रतम् आगतः एव। अत्रावसरे राजधान्यां दिल्ल्यां सुरक्षा वर्धिता अस्ति। आरक्षिभिः एतदर्थं विशेषव्यवस्थाः क्रियमाणाः सन्ति। विभिन्नेषु स्थानेषु CCTV यन्त्रद्वारा निरीक्षणं क्रियमाणमस्ति अथ सशस्त्रधारिणः वीराः अपि विभिन्नस्थानेषु नियोजिताः सन्ति। राजधान्यां तावत् आरक्षिभिः अन्वीक्षणाभियानमपि प्रवर्तमानमस्ति। अद्य धनत्रयोदशी अस्ति। दीपावलीपर्वणः शुभारम्भः वस्तुतः धनत्रयोदश्या एव भवति। धनत्रयोदशी शुभ्रतायाः समृद्धेः च प्रतीकभूता मन्यते। अद्य विशेषरूपेण लोकाः वस्तुक्रयणादिकं कुर्वन्ति। एतस्मिन् अवसरे स्वर्णरजतादीनां पात्राणां वा क्रयणं शुभाय कल्पते। अत्रावसरे आपणेषु अतिसम्मर्दः भवेत्। एतेन सहैव अद्य मृत्तिका निर्मातॄणां लक्ष्मी गणेश विष्णु सरस्वती इत्येतासां देवानां देवीनां च मूर्तिक्रयणस्य अपि परम्परा अस्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।